श्रीआञ्जनेयस्तोत्रम्। रं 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 रक्तवर्णं दिनकरवदनं तीक्ष्णदष्ट्राकरालं रं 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 रम्यतेजं गिरिचलनकरं कीर्तिपञ्चादिवक्त्रं रं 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 राजयोगं सकलशुभनिधिं सप्तभेतालभेद्यं रं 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 राक्षसान्तं सकलदिशयसं रामदूतं नमामि। खं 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 खड्गहस्तं विसज्ज्वरहरणं वेदवेदाङ्गदीपं खं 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 खड्गरूपं त्रिभुवननिलयं देवतासुप्रकाशं खं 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 कल्पवृक्षं मणिमयमकुटं मायमायास्वरूपं खं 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 कालचक्रं सकलदिशयसं रामदूतं नमामि। इं इं इन्द्रवन्द्यं जलनिधिकलनं सौम्यसाम्राज्यलाभम् इं इं सिद्धयोगं नतजनसदयम् आर्यपूजार्चिताङ्गम् इं इं सिंहनादम् अमृतकरतलम् आदि अन्त्यप्रकाशम् इं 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 चित्स्वरूपं सकलदिशयसं रामदूतं नमामि। सं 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 साक्षिरूपं विकसितवदनं पिङ्गलाक्षं सुरक्षं सं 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 सत्यगीतं सकलमुनिस्तुतं शास्त्रसम्पत्करीयं शं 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 सामवेदं निपुणसुललितं नित्यतत्त्वं स्वरूपं सं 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 सावधानं सकलदिशयसं रामदूतं नमामि। हं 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 हंसरूपं स्फुटविकटमुखं सूक्ष्मसूक्ष्मावतारं हं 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 अन्तरात्मं रविशशिनयनं रम्यगम्भीरभीमं हं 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 अट्टहासं सुरवरनिलयम् ऊर्ध्वरोमं करालं हं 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 हंसहसं सकलदिशयसं रामदूतं नमामि। रं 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 रक्तवर्णं दिनकरवदनं तीक्ष्णदष्ट्राकरालं रं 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 रम्यतेजं गिरिचलनकरं कीर्तिपञ्चादिवक्त्रं रं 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 राजयोगं सकलशुभनिधिं सप्तभेतालभेद्यं रं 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 राक्षसान्तं सकलदिशयसं रामदूतं नमामि। खं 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 खड्गहस्तं विसज्ज्वरहरणं वेदवेदाङ्गदीपं खं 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 खड्गरूपं त्रिभुवननिलयं देवतासुप्रकाशं खं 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 कल्पवृक्षं मणिमयमकुटं मायमायास्वरूपं खं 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 कालचक्रं सकलदिशयसं रामदूतं नमामि। इं इं इन्द्रवन्द्यं जलनिधिकलनं सौम्यसाम्राज्यलाभम् इं इं सिद्धयोगं नतजनसदयम् आर्यपूजार्चिताङ्गम् इं इं सिंहनादम् अमृतकरतलम् आदि अन्त्यप्रकाशम् इं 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 चित्स्वरूपं सकलदिशयसं रामदूतं नमामि। सं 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 साक्षिरूपं विकसितवदनं पिङ्गलाक्षं सुरक्षं शं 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 सत्यगीतं सकलमुनिस्तुतं शास्त्रसम्पत्करीयं शं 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 सामवेदं निपुणसुललितं नित्यतत्त्वं स्वरूपं सं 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 सावधानं सकलदिशयसं रामदूतं नमामि। हं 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 हंसरूपं स्फुटविकटमुखं सूक्ष्मसूक्ष्मावतारं हं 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 अन्तरात्मं रविशशिनयनं रम्यगम्भीरभीमं हं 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 अट्टहासं सुरवरनिलयम् ऊर्ध्वरोमं करालं। हं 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 हंसहसं सकलदिशयसं रामदूतं नमामि। रं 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 रक्तवर्णं दिनकरवदनं तीक्ष्णदष्ट्राकरालं रं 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 रम्यतेजं गिरिचलनकरं कीर्तिपञ्चादिवक्त्रं रं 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 राजयोगं सकलशुभनिधिं सप्तभेतालभेद्यं रं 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 राक्षसान्तं सकलदिशयसं रामदूतं नमामि। खं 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 खड्गहस्तं विसज्ज्वरहरणं वेदवेदाङ्गदीपं खं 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 खड्गरूपं त्रिभुवननिलयं देवतासुप्रकाशं खं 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 कल्पवृक्षं मणिमयमकुटं मायमायास्वरूपं खं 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 कालचक्रं सकलदिशयसं रामदूतं नमामि। इं इं इन्द्रवन्द्यं जलनिधिकलनं सौम्यसाम्राज्यलाभं इं इं सिद्धयोगं नतजनसदयम् आर्यपूजार्चिताङ्गम् इं इं सिंहनादम् अमृतकरतलम् आदि अन्त्यप्रकाशम् इं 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 चित्स्वरूपं सकलदिशयसं रामदूतं नमामि। सं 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 साक्षिरूपं विकसितवदनं पिङ्गलाक्षं सुरक्षं सं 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 सत्यगीतं सकलमुनिस्तुतं शास्त्रसम्पत्करीयं शं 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 सामवेदं निपुणसुललितं नित्यतत्त्वं स्वरूपं सं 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 सावधानं सकलदिशयसं रामदूतं नमामि। हं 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 हंसरूपं स्फुटविकटमुखं सूक्ष्मसूक्ष्मावतारं हं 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 अन्तरात्मं रविशशिनयनं रम्यगम्भीरभीमं हं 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 अट्टहासं सुरवरनिलयम् ऊर्ध्वरोमं करालं हं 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 हंसहसं सकलदिशयसं रामदूतं नमामि। रं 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 रक्तवर्णं दिनकरवदनं तीक्ष्णदष्ट्राकरालं रं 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 रम्यतेजं गिरिचलनकरं कीर्तिपञ्चादिवक्त्रं रं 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 राजयोगं सकलशुभनिधिं सप्तभेतालभेद्यं रं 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 राक्षसान्तं सकलदिशयसं रामदूतं नमामि। खं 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 खड्गहस्तं विसज्ज्वरहरणं वेदवेदाङ्गदीपं खं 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 खड्गरूपं त्रिभुवननिलयं देवतासुप्रकाशं खं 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 कल्पवृक्षं मणिमयमकुटं मायमायास्वरूपं खं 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 कालचक्रं सकलदिशयसं रामदूतं नमामि। इं इं इन्द्रवन्द्यं जलनिधिकलनं सौम्यसाम्राज्यलाभं इं इं सिद्धयोगं नतजनसदयम् आर्यपूजार्चिताङ्गम् इं इं सिंहनादम् अमृतकरतलम् आदि अन्त्यप्रकाशम् इं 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 चित्स्वरूपं सकलदिशयसं रामदूतं नमामि। सं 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 साक्षिरूपं विकसितवदनं पिङ्गलाक्षं सुरक्षं शं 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 सत्यगीतं सकलमुनिस्तुतं शास्त्रसम्पत्करीयं शं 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 सामवेदं निपुणसुललितं नित्यतत्त्वं स्वरूपं सं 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 सावधानं सकलदिशयसं रामदूतं नमामि। हं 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 हंसरूपं स्फुटविकटमुखं सूक्ष्मसूक्ष्मावतारं हं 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 अन्तरात्मं रविशशिनयनं रम्यगम्भीरभीमं हं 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 अट्टहासं। सुरवरनिलयम् ऊर्ध्वरोमं करालं हं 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 हंसहसं सकलदिशयसं रामदूतं नमामि। रं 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 रक्तवर्णं दिनकरवदनं तीक्ष्णदष्ट्राकरालं रं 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 रम्यतेजं गिरिचलनकरं कीर्तिपञ्चादिवक्त्रं रं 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 राजयोगं सकलशुभनिधिं सप्तभेतालभेद्यं रं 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 राक्षसान्तं सकलदिशयसं रामदूतं नमामि। खं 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 खड्गहस्तं विसज्ज्वरहरणं वेदवेदाङ्गदीपं खं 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 खड्गरूपं त्रिभुवननिलयं देवतासुप्रकाशं खं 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 कल्पवृक्षं मणिमयमकुटं मायमायास्वरूपं खं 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 कालचक्रं सकलदिशयसं रामदूतं नमामि। इं इं इन्द्रवन्द्यं जलनिधिकलनं सौम्यसाम्राज्यलाभं इं इं सिद्धयोगं नतजनसदयम् आर्यपूजार्चिताङ्गम् इं इं सिंहनादम् अमृतकरतलम् आदि अन्त्यप्रकाशम् इं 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 चित्स्वरूपं सकलदिशयसं रामदूतं नमामि। सं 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 साक्षिरूपं विकसितवदनं पिङ्गलाक्षं सुरक्षं सं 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 सत्यगीतं सकलमुनिस्तुतं शास्त्रसम्पत्करीयं शं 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 सामवेदं निपुणसुललितं नित्यतत्त्वं स्वरूपं सं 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 सावधानं सकलदिशयसं रामदूतं नमामि। हं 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 हंसरूपं स्फुटविकटमुखं सूक्ष्मसूक्ष्मावतारं हं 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 अन्तरात्मं रविशशिनयनं रम्यगम्भीरभीमं हं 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 अट्टहासं सुरवरनिलयम् ऊर्ध्वरोमं करालं हं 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 हंसहसं सकलदिशयसं रामदूतं नमामि। रं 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 रक्तवर्णं दिनकरवदनं तीक्ष्णदष्ट्राकरालं रं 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 रम्यतेजं गिरिचलनकरं कीर्तिपञ्चादिवक्त्रं रं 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 राजयोगं सकलशुभनिधिं सप्तभेतालभेद्यं रं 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 राक्षसान्तं सकलदिशयसं रामदूतं नमामि। खं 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 खड्गहस्तं विसज्ज्वरहरणं वेदवेदाङ्गदीपं खं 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 खड्गरूपं त्रिभुवननिलयं देवतासुप्रकाशं खं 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 कल्पवृक्षं मणिमयमकुटं मायमायास्वरूपं खं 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 कालचक्रं सकलदिशयसं रामदूतं नमामि। इं इं इन्द्रवन्द्यं जलनिधिकलनं सौम्यसाम्राज्यलाभं इं इं सिद्धयोगं नतजनसदयम् आर्यपूजार्चिताङ्गम् इं इं सिंहनादम् अमृतकरतलम् आदि अन्त्यप्रकाशम् इं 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 चित्स्वरूपं सकलदिशयसं रामदूतं नमामि। सं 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 साक्षिरूपं विकसितवदनं पिङ्गलाक्षं सुरक्षं शं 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 सत्यगीतं सकलमुनिस्तुतं शास्त्रसम्पत्करीयं शं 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 सामवेदं निपुणसुललितं नित्यतत्त्वं स्वरूपं सं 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 सावधानं सकलदिशयसं रामदूतं नमामि। हं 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 हंसरूपं स्फुटविकटमुखं सूक्ष्मसूक्ष्मावतारं हं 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 अन्तरात्मं रविशशिनयनं रम्यगम्भीरभीमं। हं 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 अट्टहासं सुरवरनिलयम् ऊर्ध्वरोमं करालम्। हं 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 हंसहसं सकलदिशयसं रामदूतं नमामि। रं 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 रक्तवर्णं दिनकरवदनं तीक्ष्णदष्ट्राकरालं। रं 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 रम्यतेजं गिरिचलनकरं कीर्तिपञ्चादिवक्त्रं। रं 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 राजयोगं सकलशुभनिधिं सप्तभेतालभेद्यं। रं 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 राक्षसान्तं सकलदिशयसं रामदूतं नमामि। खं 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 खड्गहस्तं विसज्ज्वरहरणं वेदवेदाङ्गदीपं। खं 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 खड्गरूपं त्रिभुवननिलयं देवतासुप्रकाशं। खं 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 कल्पवृक्षं मणिमयमकुटं मायमायास्वरूपं। खं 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 कालचक्रं सकलदिशयसं रामदूतं नमामि। इं इं इन्द्रवन्द्यं जलनिधिकलनं सौम्यसाम्राज्यलाभम्। इं इं सिद्धयोगं नतजनसदयम् आर्यपूजार्चिताङ्गम्। इं इं सिंहनादम् अमृतकरतलम् आदि अन्त्यप्रकाशम्। इं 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 चित्स्वरूपं सकलदिशयसं रामदूतं नमामि। सं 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 साक्षिरूपं विकसितवदनं पिङ्गलाक्षं सुरक्षं। सं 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 सत्यगीतं सकलमुनिस्तुतं शास्त्रसम्पत्करीयं। शं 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 सामवेदं निपुणसुललितं नित्यतत्त्वं स्वरूपं। सं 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 सावधानं सकलदिशयसं रामदूतं नमामि। हं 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 हंसरूपं स्फुटविकटमुखं सूक्ष्मसूक्ष्मावतारं। हं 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 अन्तरात्मं रविशशिनयनं रम्यगम्भीरभीमं। हं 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 अट्टहासं सुरवरनिलयम् ऊर्ध्वरोमं करालम्। हं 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 हंसहसं सकलदिशयसं रामदूतं नमामि। रं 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 रक्तवर्णं दिनकरवदनं तीक्ष्णदष्ट्राकरालं। रं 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 रम्यतेजं गिरिचलनकरं कीर्तिपञ्चादिवक्त्रं। रं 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 राजयोगं सकलशुभनिधिं सप्तभेतालभेद्यं। रं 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 राक्षसान्तं सकलदिशयसं रामदूतं नमामि। खं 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 खड्गहस्तं विसज्ज्वरहरणं वेदवेदाङ्गदीपं। खं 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 खड्गरूपं त्रिभुवननिलयं देवतासुप्रकाशं। खं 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 कल्पवृक्षं मणिमयमकुटं मायमायास्वरूपं। खं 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 कालचक्रं सकलदिशयसं रामदूतं नमामि। इं इं इन्द्रवन्द्यं जलनिधिकलनं सौम्यसाम्राज्यलाभम्। इं इं सिद्धयोगं नतजनसदयम् आर्यपूजार्चिताङ्गम्। इं इं सिंहनादम् अमृतकरतलम् आदि अन्त्यप्रकाशम्। इं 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 चित्स्वरूपं सकलदिशयसं रामदूतं नमामि। सं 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 साक्षिरूपं विकसितवदनं पिङ्गलाक्षं सुरक्षं। शं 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 सत्यगीतं सकलमुनिस्तुतं शास्त्रसम्पत्करीयं। शं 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 सामवेदं निपुणसुललितं नित्यतत्त्वं स्वरूपं। सं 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 सावधानं सकलदिशयसं रामदूतं नमामि। हं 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 हंसरूपं स्फुटविकटमुखं सूक्ष्मसूक्ष्मावतारं। हं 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 अन्तरात्मं। रविशशिनयनं रम्यगम्भीरभीमं हं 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 अट्टहासं सुरवरनिलयम् ऊर्ध्वरोमं करालं हं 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 हंसहसं सकलदिशयसं रामदूतं नमामि। रं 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 रक्तवर्णं दिनकरवदनं तीक्ष्णदष्ट्राकरालं रं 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 रम्यतेजं गिरिचलनकरं कीर्तिपञ्चादिवक्त्रं रं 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 राजयोगं सकलशुभनिधिं सप्तभेतालभेद्यं रं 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 राक्षसान्तं सकलदिशयसं रामदूतं नमामि। खं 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 खड्गहस्तं विसज्ज्वरहरणं वेदवेदाङ्गदीपं खं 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 खड्गरूपं त्रिभुवननिलयं देवतासुप्रकाशं खं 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 कल्पवृक्षं मणिमयमकुटं मायमायास्वरूपं खं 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 कालचक्रं सकलदिशयसं रामदूतं नमामि। इं इं इन्द्रवन्द्यं जलनिधिकलनं सौम्यसाम्राज्यलाभं इं इं सिद्धयोगं नतजनसदयम् आर्यपूजार्चिताङ्गम् इं इं सिंहनादम् अमृतकरतलम् आदि अन्त्यप्रकाशम् इं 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 चित्स्वरूपं सकलदिशयसं रामदूतं नमामि। सं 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 साक्षिरूपं विकसितवदनं पिङ्गलाक्षं सुरक्षं सं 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 सत्यगीतं सकलमुनिस्तुतं शास्त्रसम्पत्करीयं शं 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 सामवेदं निपुणसुललितं नित्यतत्त्वं स्वरूपं सं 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 सावधानं सकलदिशयसं रामदूतं नमामि। हं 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 हंसरूपं स्फुटविकटमुखं सूक्ष्मसूक्ष्मावतारं हं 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 अन्तरात्मं रविशशिनयनं रम्यगम्भीरभीमं हं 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 अट्टहासं सुरवरनिलयम् ऊर्ध्वरोमं करालं हं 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 हंसहसं सकलदिशयसं रामदूतं नमामि। रं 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 रक्तवर्णं दिनकरवदनं तीक्ष्णदष्ट्राकरालं रं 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 रम्यतेजं गिरिचलनकरं कीर्तिपञ्चादिवक्त्रं रं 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 राजयोगं सकलशुभनिधिं सप्तभेतालभेद्यं रं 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 राक्षसान्तं सकलदिशयसं रामदूतं नमामि। खं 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 खड्गहस्तं विसज्ज्वरहरणं वेदवेदाङ्गदीपं खं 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 खड्गरूपं त्रिभुवननिलयं देवतासुप्रकाशं खं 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 कल्पवृक्षं मणिमयमकुटं मायमायास्वरूपं खं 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 कालचक्रं सकलदिशयसं रामदूतं नमामि। इं इं इन्द्रवन्द्यं जलनिधिकलनं सौम्यसाम्राज्यलाभं इं इं सिद्धयोगं नतजनसदयम् आर्यपूजार्चिताङ्गम् इं इं सिंहनादम् अमृतकरतलम् आदि अन्त्यप्रकाशम् इं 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 चित्स्वरूपं सकलदिशयसं रामदूतं नमामि। सं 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 साक्षिरूपं विकसितवदनं पिङ्गलाक्षं सुरक्षं शं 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 सत्यगीतं सकलमुनिस्तुतं शास्त्रसम्पत्करीयं शं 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 सामवेदं निपुणसुललितं नित्यतत्त्वं स्वरूपं सं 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 सावधानं सकलदिशयसं रामदूतं नमामि। हं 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 हंसरूपं स्फुटविकटमुखं सूक्ष्मसूक्ष्मावतारं। हं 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 अन्तरात्मं रविशशिनयनं रम्यगम्भीरभीमं। हं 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 अट्टहासं सुरवरनिलयम् ऊर्ध्वरोमं करालम्। हं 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 हंसहसं सकलदिशयसं रामदूतं नमामि। रं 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 रक्तवर्णं दिनकरवदनं तीक्ष्णदष्ट्राकरालं। रं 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 रम्यतेजं गिरिचलनकरं कीर्तिपञ्चादिवक्त्रं। रं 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 राजयोगं सकलशुभनिधिं सप्तभेतालभेद्यं। रं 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 राक्षसान्तं सकलदिशयसं रामदूतं नमामि। खं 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 खड्गहस्तं विसज्ज्वरहरणं वेदवेदाङ्गदीपं। खं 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 खड्गरूपं त्रिभुवननिलयं देवतासुप्रकाशं। खं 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 कल्पवृक्षं मणिमयमकुटं मायमायास्वरूपं। खं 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 कालचक्रं सकलदिशयसं रामदूतं नमामि। इं इं इन्द्रवन्द्यं जलनिधिकलनं सौम्यसाम्राज्यलाभं। इं इं सिद्धयोगं नतजनसदयम् आर्यपूजार्चिताङ्गम्। इं इं सिंहनादम् अमृतकरतलम् आदि अन्त्यप्रकाशम्। इं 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 चित्स्वरूपं सकलदिशयसं रामदूतं नमामि। सं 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 साक्षिरूपं विकसितवदनं पिङ्गलाक्षं सुरक्षं। सं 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 सत्यगीतं सकलमुनिस्तुतं शास्त्रसम्पत्करीयं। शं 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 सामवेदं निपुणसुललितं नित्यतत्त्वं स्वरूपं। सं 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 सावधानं सकलदिशयसं रामदूतं नमामि। हं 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 हंसरूपं स्फुटविकटमुखं सूक्ष्मसूक्ष्मावतारं। हं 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 अन्तरात्मं रविशशिनयनं रम्यगम्भीरभीमं। हं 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 अट्टहासं सुरवरनिलयम् ऊर्ध्वरोमं करालं। हं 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 हंसहसं सकलदिशयसं रामदूतं नमामि। आञ्जनेय स्तोत्रं सम्पूर्णम्। प्रिय दर्शकों, माता आंजनेय कृत हनुमान जी का यह स्तोत्र बहुत ही प्रभावशाली है। इस स्तोत्र के 11 पाठ श्रवण करने से सभी प्रकार के संकटों से मुक्ति मिलती है, सुख शांति सौभाग्य प्राप्त होता है, कार्य सिद्ध होते हैं। आप इसका पाठ अवश्य श्रवण करें और चैनल को भी सब्सक्राइब करें, शेयर करें, लाइक करें। मिलते हैं अगले वीडियो में। जय श्री राम।